वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। शङ्करं शङ्कराचार्यं केशवं बादरायणम् सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणम् तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। नत्वा श्रीभारती तीर्थविद्यारण्यमुनीश्वरौ नत्वा श्रीभारती तीर्थ श्रीभारतीतीर्थविद्यारण्यमुनीश्वरौ अधीमहे पञ्चदशीं कैवल्यपदसिद्धये। अधीमहे पञ्चदशीं कैवल्यपदसिद्धये। चित्रदीप प्रकरणम् 18तमः श्लोकः। कूटस्थो ब्रह्मजीवेशाभित्येवं चिच्चतुर्विधा। कूटस्थो ब्रह्मजीवेशाभित्ति घटाकाशमहाकाशो जलाकाशाभ्रखे यथा। घटाकाशमहाकाशो जलाकाशाभ्रखे यथा। घटावच्छिन्नखे नीरं यत्तत्र प्रतिबिम्बितः। घटाविच्छिन्नखे नीरं यत्तत्र प्रतिबिम्बितः। साभ्रनक्षत्र आकाशो जलाकाश उदीर्यते।
साभ्रनक्षत्र आकाशो नक्षत्राकाशो जलाकाश जलाकाश उदीर्यते उदीर्यते आकाश दृष्टांत द्वारा दार्ष्टान्तिक चैतन्यस्य प्रतिपादनं करोति आचार्यः। अत्र आकाशस्य भेदाः सन्ति। कति भेदाः? चत्वारः भेदाः दृष्टान्ते। दृष्टान्तपक्षे चत्वारः भेदाः इत्युक्ते चत्वारः आकाशाः सन्ति दृष्टान्ते। घटाकाशः, महाकाशः, जलाकाशः, मेघाकाशः अथवा अभ्रकम्। कः घटाकाशः? घट उपाधिकृतः घटाकाशः। घट उपाधिकृतः घटाकाशः। महाकाशः घटा घटादि उपाधिभिः यः आकाशः अपरिच्छिन्नः भवति सः महाकाशः। जलाकाशः कः? तदुक्तम् 19 श्लोके। घटावचिन्ने नीरं यत् तत्र प्रतिबिम्बितः साभ्रनक्षत्र आकाशः जलाकाशः। इत्युक्ते घटे स्थिते जले प्रतिबिम्बितः आकाशः जलाकाशः इति उच्यते, उदीर्यते। अनन्तरं मेघाकाशः कः इति अग्रिमे श्लोके उक्तम् अस्ति। मेघाकाशः मेघेषु प्रतिबिम्बितः आकाशः अभ्रकम् इति उच्यते, अथवा मेघाकाशः। कथं मेघेषु आकाशस्य प्रतिबिम्बः भवति इति पृच्छेत्। मेघः इत्युक्ते मेघस्थितः सूक्ष्म बिन्दुषु सूक्ष्म जल बिन्दवः सन्ति मेघेषु। तस्मिन् सूक्ष्म जल बिन्देषु प्रतिबिम्बितः आकाशः मेघाकाशः अथवा अभ्रकम्। तद्वत् दार्ष्टान्तिके, इदानीं दार्ष्टान्तिके अपि चितः चित् स्वरूपस्य भेदाः सन्ति। कति? चत्वारः। चित् चतुर्विधा भवति। कूटस्थः, ब्रह्म, जीव तथा ईशः। ईशः अथवा ईश्वरः, ईशः इति चित् चतुर्विधा। कूटस्थः कूटस्थः इत्युक्ते बुद्ध्यादि उपाधिकृतं चैतन्यम् अनवच्छिन्नम् अवच्छिन्नं चैतन्यम्। यत् चैतन्यं परिच्छिन्नम् अवच्छिन्नं भवति बुद्ध्यादि उपाधिना, अतः बुद्ध्यादि उपाधिकृतं चैतन्यं। बुद्धि उपाधि न तु बुद्ध्यादि, बुद्ध्या एव बुद्धि उपाधिकृतं चैतन्यं। बुद्धि उपाधिकृतं चैतन्यं कूटस्थ चैतन्यम्। दृष्टान्ते कूटस्थः घटाकाशस्थानीयः। यथा घटः यथा घटाका यथा घट उपाधिकृतः आकाश घटाकाशः, तद्वत् बुद्धि उपाधिकृतं चैतन्यं कूटस्थ चैतन्यम्। अतः घट आकाशस्थानीयः कूटस्थः। ब्रह्मचैतन्यं यथा
मेघाकाशः अपरिच्छिन्नः भवति तद्वत् देशकालवस्तु अपरिच्छेदशून्यं यत् चैतन्यं भवति सर्वव्यापी तत् ब्रह्मचैतन्यम्। अतः महाकाशस्थानीयं ब्रह्मचैतन्यम् कंपेरेबल टू महाकाश। अह जीवः बुद्धौ प्रतिबिंबितं चैतन्यं चिदाभासः जीवः। यत् चैतन्यं बुद्धौ प्रतिबिंबितं भवति चित् आभासः चितः आभासः रिफ्लेक्शन ऑफ चित् इन द बुद्धि अतः चिदाभासः जीवः इति उच्यते। अन्यत्रापि जीवः कः इति अस्माभिः द्रष्टुं पञ्चदश्यामेव अधिष्ठान चैतन्यं लिंगस्थ प्रतिबिंबित चैतन्यं तथा उपाधिः एतेषां त्रयाणां मिश्रः एव जीवः इति अन्यत्र पञ्चदश्याम् उच्यते। अत्र चिदाभासः बुद्धौ प्रतिबिंबितं चैतन्यं चिदाभासः जीवः इति उच्यते। दृष्टान्ते जलाकाशस्थानीयः जीवः अन्ते अस्ति ईशः जीवेशावित्येवं जीवेषु इति एवं जीवश्च ईशश्च जीवेषु इतरेतर द्वन्द्वसमासः इति एवं चित् चतुर्विधा भवति। ईश्वरः माया उपाधि सहितं मायायां यत् चैतन्यं प्रतिबिंबितं भवति तत् चैतन्यम् ईश्वरः इति। दृष्टान्ते मेघाकाशस्थानीयः ईश्वरः इति अग्रिमश्लोके विस्तारेण आचार्येण प्रत्येकम् आकाशस्य चैतन्यस्यापि विवरणं क्रियते। अत्र घटस्य अन्तः विद्यमानः अवकाशः घटाकाशः। घटः जलेन पूरितः भवति तत्र घटस्य अन्ते विद्यमानः अवकाशः स्पेस घटाकाशः भवति। घटेन पूरितं जलम् उपाधिः तस्मिन् जले दृश्यमानः महाकाशस्य आभासः जलाकाशः। अतः दृष्टान्ते घट अवच्छिन्न चैतन्यं घट अवच्छिन्नकं के तस्मिन् नीरं जलमस्ति तत्र प्रतिबिम्बितः आकाशः साब्रनक्षत्र आकाशः जलाकाशः उच्यते। दृष्टान्ते घटस्थ जलम् उपाधिः दाष्टान्ते बुद्धिः उपाधिः। दृष्टान्ते घटावच्छिन्नकम् इति उक्तं दाष्टान्ते शरीर अवच्छिन्नं साक्षी चैतन्यं कूटस्थ चैतन्यं। दृष्टान्ते घटस्थ जलम् उपाधिः दाष्टान्ते बुद्धिः उपाधिः अंतःकरणम् उपाधिः। दृष्टान्ते साभ्रनक्षत्रम् आकाशः महाकाशः। दाष्टान्ते ब्रह्मचैतन्यं भवति। जले प्रतिबिंबितः आकाशः जलाकाशः बुद्धि उपाधि सहितं यष्टि चैतन्यं यथा वेदान्तसारे उक्तं चिदाभासः जीवः। मेघेषु इत्युक्ते मेघस्थित सूक्ष्म जल बिंदुषु प्रतिबिंबितः आकाशः अभ्राकाशः अथवा मेघाकाशः। दाष्टान्ते
माया उपाधिसहितं समष्टिचैतन्यं चिदाभासः ईश्वरः इति। ईश्वरः अपि चिदाभासः, जीवः अपि चिदाभासः एव, किन्तु उपाधिभेदात्। समष्टिचैतन्यं, माया उपगीतं समष्टिचैतन्यं चिदाभासः ईश्वरः। अज्ञान उपाधि, अज्ञान उपाधि अथवा बुद्धि उपाधि सहितं व्यष्टि चैतन्यं चिदाभासः जीवः। इदानीं जलाकाश कः इति उक्तः। इदानीं महाकाशः कः इति आचार्यः 20तम श्लोके वदति। इदानीं पश्यामः। महाकाशस्य मध्ये यन्मेघमण्डलमीक्ष्यते महाकाशस्य आकाशस्य मध्ये मध्ये यन्मेघमण्डलमीक्ष्यते यन्मेघमण्डलमीक्ष्यते प्रतिबिम्बतया तत्र मेघाकाशो जले स्थितः। प्रतिबिम्बतया प्रतिबिम्बतया तत्र तत्र मेघाकाशो मेघाकाशो जले जले स्थितः। स्थितः। महान् च असौ आकाशः महाकाशः। कर्मधारय महाकाशः, महाकाशस्य मध्ये यत् मेघमण्डलम् ईक्षते कर्मणि, ईक्षेते ईक्षन्ते कर्मणि ईक्ष्यते ईक्ष्येते ईक्ष्यन्ते मेघमण्डलम् ईक्ष्यते महाकाशस्य मध्ये प्रतिबिम्बितया। इत्थम्भूते तृतीया। प्रतिबिम्बितया तत्र मेघाकाशः कुत्र स्थितः? जले। कुत्र? जले स्थितः इति। तत्र मेघाकाशः अथवा पूर्वम् उक्तम् अभ्रखम् इति। ख इति इत्यस्य अर्थः आकाशः, अभ्र इत्युक्ते मेघः, अतः एव पूर्वमुक्तम् अभ्रखम् इति। जलाकाशाभ्रके अभ्रख, अभ्रके तस्मिन् अभ्रके। अभ्र इति इत्युक्ते मेघः इत्यर्थः। ख इति पदस्य अर्थः आकाशः, अतः के गच्छति इति खगः। अभ्रकम् इति शब्दस्य अन्यनाम एव मेघाकाशः। मेघं, गगने मेघमण्डलं दृश्यते, मेघानां मण्डलं, मेघमण्डलं दृश्यते। तत् कीदृशं तत् मेघमण्डलम् इति पृच्छेत्? सूक्ष्मजलबिन्दूनां समूहः एव मेघमण्डलम्। यदा मेघसमूहं दृश्यते तत्र तस्मिन् मेघमण्डले अनंत सूक्ष्म जलबिन्दवः वर्तन्ते। तेषु महाकाशस्य प्रतिबिम्बः भवति। मेघस्थजलबिन्दुषु प्रतिबिम्बितः आकाशः मेघाकाशः। यद्यपि सः आकाशः महाकाशस्य एव अंशः, तथापि मेघानां सम्बन्धात् पृथक् निर्दिश्यते, पृथक् इव निर्दिश्यते। अत्र सः आकाशः मेघान् आवृत्य मेघैः परिच्छिन्नः इव भासते। अतः दृष्टान्ते महाकाशः, दाष्टान्ते
शुद्ध चैतन्यम ब्रह्म चैतन्यम। दृष्टान्ते मेघमंडलम, दाष्टान्ते दाष्टान्ते मेघमंडलम, दृष्टान्ते समष्टि माया। मेघमंडलम दृष्टान्ते मेघमंडलम यत् दृष्टान्ते मेघमंडलम भवति, दाष्टान्ते समष्टि माया। अत्र अन्य विषयः अपि अस्ति। मेघाः कुत्र उत्पद्यन्ते? आकाशे एव। मेघाः आकाशे एव उत्पद्यन्ते। भवतु कुत्र आश्रयन्ति, कुत्र भवन्ति ते? आकाशे एव, आकाशम् एव आश्रयन्ति मेघाः। ये मेघाः आकाशे उत्पद्यन्ते, आकाशम् एव आश्रयन्ति, आकाशं च आवृण्वन्ति। आवृण्वन्ति मेघाः, आवृणोति, आवृण्वन्ति। तथा एव दाष्टान्ते पश्यतु। माया कुत्र तिष्ठति, कुत्र भवति? ब्रह्मणि एव। ईश्वरादीना एव माया। माया कुत्र भवति? ब्रह्मणि एव। मायायाः स्वातन्त्र्यत्वं नास्ति। माया तु ईश्वरादीना माया। अतः एव उच्यते माया तु प्रकृतिं विद्या, मायिनं तु महेश्वरम् इति। माया तु ईश्वरस्य विभूतिः। तेन तया एव ईश्वरः ब्रह्म, तया एव ब्रह्म ईश्वरः भवति, सर्वज्ञः सर्वशक्तिमान् इत्यादि गुणान्विताः भवन्ति। गुणान्विताः इत्यादि गुणान्विताः भवन्ति। इत्यादि गुणैः अन्वितः भवति ईश्वरः। अतः माया ब्रह्मणि एव तिष्ठति, ब्रह्म एव आश्रयति। ब्रह्माश्रया माया इत्येव तत्त्वबोधे अपि अस्माभिः दृष्टं। ब्रह्माश्रया माया, ब्रह्मणि एव तिष्ठति, ब्रह्म एव आश्रयति। यथा मेघाः आकाशे उत्पद्यन्ति, आकाशमेव आश्रयन्ति, तथा एव माया अपि ब्रह्मणि एव तिष्ठति, ब्रह्म एव आश्रयति। अतः दृष्टान्ते यत् मेघमण्डलं, दाष्टान्ते समष्टि माया भवति। अनन्तरं दृष्टान्ते मेघेषु सूक्ष्म जलबिन्दवः सन्ति। मेघस्थं जलमस्ति, जलं दाष्टान्ते वक्तुं शक्यते। मायायाः अपि सूक्ष्माः वासनाः सन्ति। ताः एव जगत् उत्पत्तेः बीजानि भवन्ति। जीवानां समष्टि जीवानां जीवानां कर्म अथवा वासनाः कुत्र सन्ति? मायायामेव। तदेव आगामि अग्रिम सृष्टौ बीजानि भवन्ति। दृष्टान्ते मेघेषु प्रतिबिम्बितः आकाशः मेघाकाशः। दाष्टान्ते मायायाम् अथवा समष्टि अज्ञान उपादौ प्रतिबिम्बितं चैतन्यम् ईश्वरः इति उच्यते। अस्माभिः वेदान्तसारे अपि दृष्टम्। ईश्वरः इति इत्युक्ते अन्तर्यामी, जगतः नियन्ता, जगन्नियन्ता इति। इदानीं पश्यतु, महाकाशः सर्वव्यापी। महाकाशस्य इत्युक्ते सः आकाशः सर्वव्यापी विस्तीर्णः आकाशः, तस्य महाकाशस्य
महाकाशस्य मध्ये मध्ये इत्युक्ते अन्तरे यः मेघमण्डलं जलानां जलबिन्दूनां समूहः मेघमण्डलं तत्र मेघानां मण्डलं मेघमण्डलं तत्र तस्मिन् मेघमण्डले जले तस्मिन् मेघमण्डले स्थितः विद्यमानः सूक्ष्मेषु जलबिन्दुषु भासमानः आकाशः कथं प्रतिबिम्बितया तस्मिन् जलबिन्दुषु आकाशस्य प्रतिबिम्बभावेन मेघाकाशः भासमानः मेघाकाशः स्थितः प्रतिबिम्बितया प्रतिबिम्बितया इति पदस्य प्रतिबिम्बिता प्रतिबिम्बस्य भावः प्रतिबिम्बितत्वम् अथवा प्रतिबिम्बिता इति स्त्रीलिङ्गे तस्य भावः त्वतलौ तल् प्रत्ययं योजयित्वा प्रतिबिम्बिता इति रूपं सिद्ध्यति प्रतिबिम्बिता इति प्रतिबिम्बिता इत्युक्ते प्रतिबिम्बयुक्ता आकाशः अथवा दृष्टान्ते दाष्टान्ते चित् चैतन्यं भवतु तया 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 इति प्रतिबिम्बितया इत्थं भवति तृतीया अतः मेघाकाशः मेघस्थ जलं गृह्णाति मेघानां वर्षणे हेतुः भवति तथा एव ईश्वरः माया उपाधिं स्वीकृत्य सर्वज्ञः भवति सर्वशक्तिमान् भवति जगत्कारणं च भवति सः मेघाकाशः अथवा अभ्रकं महाकाशात् भिन्नः वा इति पृच्छेत् न कथं भिन्नः भवति उपाधि कृतभेदात् महाकाशः मेघाकाशः इव दृश्यते यथा ईश्वरः तथा एव ईश्वरः तथा एव ईश्वरः अपि शुद्ध चैतन्यस्य शुद्ध ब्रह्मणः भिन्नः न भवति यत् शुद्ध चैतन्यं पूर्णं चैतन्यम् अस्ति तदेव माया उपाधिना परिच्छिन्नवत् दृश्यते तस्य एव ईश्वरः ईशः इति नाम अतः अस्मिन् श्लोके मेघाकाशकः इति उक्तम् अग्रिमश्लोकं पठामः अत्र टीका तु एकवाक्यम् एव टीका अब्राकाशं व्युत्पादयति महाकाशस्य इति तत्र मेघमण्डले यत् जलं तस्मिन् इत्यर्थः स्पष्टमेव अब्राकाशं कः इति आचार्यः वदति अब्राकाशम् इत्युक्ते मेघाकाशः महाकाशस्य इति मेघमण्डले यत् जलं तस्मिन् एव यः आकाशः प्रतिबिम्बितया भवति सः आकाशः मेघाकाशः अथवा अब्रकम् इदानीं 21 मेघांशरूपमुदकं तुषाराकारसंस्थितम् मेघांशरूपमुदकं तुषाराकारसंस्थितम् तत्र प्रतिबिम्बोऽयं नीरत्वादनुमीयते तत्र प्रतिबिम्बोऽयं नीरत्वादनुमीयते गतश्लोके किम् उक्तं मेघमण्डले भासमानः आकाशः मेघाकाशः इति उक्तम् अत्र प्रश्नः उदेति आकाशस्य प्रतिबिम्बः
कथं भवति मेघमण्डले तत्र जलं साक्षात् मेघेषु जलं न भवति, कथम् आकाशस्य प्रतिबिम्बः कथं भवति इति पृच्छेत् इति शङ्का अस्ति। तस्य निवारणम् आचार्यः अत्र क्रियते। मेघाः एव गगने दृश्यन्ते, जलं न, कथम् आकाशस्य प्रतिबिम्बः भवति तत्र इति शङ्का। शङ्कायाः निवारणम् अत्र आचार्यः क्रियते। तुषाकार संस्थितम्, संस्थितम् अवस्थितम्, तुषाकार सूक्ष्म अवयव रूपेण, सूक्ष्म अवयव रूपेण संस्थितं तत्र। सूक्ष्म अवयव इत्युक्ते जल, मेघाः दृश्यन्ते किन्तु सूक्ष्म जलं दृश्यते। सूक्ष्म जलात् एव स्थूल जलम् इत्युक्ते वर्षाणि भवन्ति। अतः अत्र उच्यते तुषाकार संस्थितम्, मेघांशरूपम् उदकम् अस्ति, तत्र तस्मिन् उदके नीरत्वात् जलत्वात् इति हेतौ, नीरत्वात् जलत्वात् अयं ख प्रतिबिम्बः, ख प्रतिबिम्बः आकाश प्रतिबिम्बः, आकाशस्य प्रतिबिम्बः अयम् अनुमीयते, अनुमीयते इति अनुमानं क्रियते। घटे इदानीं पश्यतु, घटे जलमस्ति, जलं तु दृश्यते एव, प्रत्यक्षं दृश्यते, घटे स्थितं जलं प्रत्यक्षं दृश्यते। अतः तत्र आकाशस्य प्रतिबिम्बः चक्षुर्भ्यां ग्रहीतुं शक्यते, जलाकाशः। किन्तु आकाशे स्थितेषु मेघेषु जलं कुत्र दृश्यते? तत्र तु केवलं किं दृश्यते? धूम आकारः एव, धूमाकारः एव दृश्यते। आकाशस्य प्रतिबिम्बः कथं, कुत्र दृश्यते, कथं दृश्यते इति वक्तुं शक्यते इति संशयः अस्ति। तस्य संशयस्य निवारणाय अत्र आचार्यः विद्यारण्य मुनिः वदति, यद्यपि मेघेषु स्थूलं जलं न पश्यामः, तथापि मेघानां स्वरूपं कीदृशम् अस्ति इति चिन्तयामः चेत्, मेघाः तु वस्तुतः तुषारकारसंस्थिताः भवन्ति। इत्युक्ते अतिसूक्ष्मजलबिन्दूनां समूहाः एव मेघाः। तत्र सूक्ष्मरूपेण उदकं मेघांशरूपम् उदकं सूक्ष्मरूपेण उदकं जलं विद्यते एव। अतः नीरत्वात् तत्र आकाशस्य प्रतिबिम्बितः भवति इति कल्पनीयः, भवति इति वक्तुं शक्यते। यद्यपि सः प्रतिबिम्बः अस्माकं चक्षुभ्यां पृथक् रूपेण न दृश्यते, यथा घटस्थ जलं दृश्यते तद्वत् न दृश्यते, तथापि जलस्य सूक्ष्म बिन्दवः सन्ति, जलस्य सत्त्वात् आकाशस्य प्रतिबिम्बः भवति इति अनुमीयते, अनुमानेन ज्ञातुं शक्यते। सः आकाशः एव, सः प्रतिबिम्बः आकाशः एव, मेघेषु प्रतिबिम्बः आकाशः एव मेघाकाशः इति उच्यते। तुषाराकारं जलम् इति यत्
उच्यते दृष्टान्ते दाष्टान्ते समष्टिमाया इत्युक्ते अविद्या समष्टिमाया या सा तु सूक्ष्म वासनानां संस्काराणां समूहभूता जीवानां सूक्ष्म वासनानां समूहभूता अस्ति माया। यद्यपि मेघेषु स्थितेषु जलबिन्दवः न दृश्यन्ते यथा न दृश्यन्ते न तु यद्यपि यथा न दृश्यन्ते तथा एव अविद्यायाः मायाया अविद्यायाः सूक्ष्माः संस्काराः न दृश्यन्ते चक्षुषा न दृश्यन्ते अत एव माया माया एव कारणं भवति जगत् कारणं। यथा मेघस्थजलबिन्दवः वर्षकारणं भवति तद्वत् माया जगत् उत्पत्तेः कारणं भवति। अनन्तरं ख प्रतिबिम्बः मेघाकाशः दृष्टान्ते मायायां प्रतिबिम्बितं चैतन्यम् ईश्वरः इति यत्र दृष्टान्त दाष्टान्तयोः सम्बन्धं ज्ञात्वा कीदृशं सम्बन्धः अस्ति किमुच्यते दृष्टान्तेन इति ज्ञात्वा पठामः चेत् सम्यक् अवगमनं भवति। अतः तुषाराकारजलं माया भवति मेघाकाशः दाष्टान्ते ईश्वरः इति। तुषार आकार संस्थितं तुषार इत्युक्ते हिम इत्यर्थः तुषार हिम अपि जलमेव हिमबिन्दूनां तुषार आकारेण हिम आकार स्थितं भवति सम्यक् स्थितं भवति सूक्ष्मरूपेण संस्थितम् अतः सम्यक् स्थितं तुषारस्य आकारः तुषाराकारः आकारेण संस्थितम्। मेघांशरूपं मेघस्य अंशरूपेण वर्तमानं मेघांश रूपं नीरत्वात् जलमयत्वात् इति हेतौ पंचमी तेन तत्र क प्रतिबिम्बः भवति। अयं प्रतिबिम्बः दृश्यमानः आकाशः मेघाकाशः इति अनुमीयते। चक्षुषा यद्यपि अदृष्टं भवति तथापि अनुमानेन वक्तुं शक्यते। यद्यपि स्थूल जल अभावे मेघेषु सूक्ष्म जल बिन्दूनां भावात् सद्भावात् आकाशस्य प्रतिबिम्बः भवति इति अनुमीयते यथा दृष्टान्ते तथा दाष्टान्ते एव अपि। दाष्टान्ते स्थूलजगतः सुषुप्तौ अथवा प्रलये स्थूलजगतः अभावे अपि सूक्ष्मानां वासनानां सत्त्वात् चैतन्यस्य प्रतिबिम्बः भवति एव। सः ईश्वरः माया उपाधिना सर्वज्ञः भवति अतः एव जगतः कर्ता भवति जगत् सृजति इति। किन्तु सः ईश्वरः अपि वास्तविकतया चैतन्यात् न भिन्नं न भवति। ईश्वरः भिन्नः न भवति। निरुपाधिकं शुद्धचैतन्यं ब्रह्मचैतन्यं माया उपाधिकृत चैतन्यम् ईश्वरः इति भवतु। इदानीं टीका ननु इति अत्र पूर्वपक्षी आक्षेपं कृतवान्। ननु
मेघजल जलस्य अप्रतीयमानत्वात् अप्रतीयमानत्वात् नभसः तत्र अप्रतीयमानत्वात् नभसः न तु अभसः अभसः नभसः नभसः नभः इति नभस् शब्दः अस्ति किल नपुंसकलिङ्गे नभः नभसि नमांसि नभसः तत्र कथं प्रतिबिम्बितत्व ज्ञानम् इति आकांक्षायाम् आग मेघजलस्य अप्रतीयमानत्वात् मेघजलं प्रतीयते वा मेघेषु न मेघजलं न प्रतीयते मेघेषु अप्रतीयमानत्वात् नभसः तत्र आकाशस्य नभसः इत्युक्ते आकाशः आकाशस्य कथं प्रतिबिम्बितत्वम् अस्ति इति आकांक्ष्य आह तत्र मेघांशेति मेघस्थजलस्य प्रत्यक्षेन अनुपलम्बे अपि मेघस्थजलं प्रत्यक्षेन उपलम्बं वा न अतः अनुपलम्बे यद्यपि न दृश्यते प्रत्यक्षेन प्रत्यक्ष प्रमाणैः इत्युक्ते चक्षुर्भ्यां न दृश्यते किन्तु वृष्टिलक्षणकार्येण तस्मादेव वृष्टिः भवति अतः वृष्टिः कार्यं भवति कारणं मेघस्थजलम् अतः कार्यकारणरीत्या वक्तुं शक्यते मेघेषु जलम् एव अस्ति इति वृष्टिलक्षणकार्येण मेघे तद् उपादानम् उदकम् अस्ति सूक्ष्म अवयव रूपम् न तु स्थूल भूतं किन्तु सूक्ष्मभूतं सूक्ष्म अवयव रूपं जलम् अस्ति इति अनुमीयते इति अनुमानं कर्तुं शक्यते यत्र यत्र धूमः तत्र तत्र वह्निः धूमः दृश्यते अतः वह्निः अस्ति इति यथा अनुमानं क्रियते तद्वदेव वृष्टिः भवति कस्मात् केभ्यः आकाशेभ्यः मेघेभ्यः अतः मेघेषु जलम् अस्ति इति अनुमानं कर्तुं शक्यते तेन अतः अनुमीयते उदकत्वेन इव लिङ्गेन यदा उदकम् अस्ति उदकमेव लिङ्गः भवति तत्र महाकाशस्य प्रतिबिम्बः सम्भवति अतः प्रतिबिम्बितत्वम् विमतं जलम् आकाशबिम्बवत् भवितुम् अर्हति विमतं जलं सूक्ष्मजले आकाशस्य प्रतिबिम्बः भवति इति ज्ञातुं शक्यते जलत्वात् घटगतजलवत् अनुमानेन यथा घटस्थितजलम् अस्ति घटगतजलवत् इति यथा घटे जलम् अस्ति तद्वत् तत्तु दृश्यते तद्वत् मेघेषु अपि जलबिन्दवः सन्ति इति अनुमीयते अनुमानेन मेघांशरूपे जले अपि आकाश प्रतिबिंबित सद्भावः जले मेघांश रूपे जले इत्युक्ते मेघस्थ जले मेघांश रूपे जले अपि आकाशस्य प्रतिबिंबस्य भावः सद्भावः अस्ति इति अवगम्यते इत्यर्थः प्रतिबिंबित सद्भावः आकाशस्य the presence of the reflection of the akasha in the waters of the cloud can be inferred ityartah idanim shloka 22 adhishtanataya dehad
द्वयावच्छिन्नचेतनः अधिष्ठानतया अधिष्ठानतया देहद्वया द्वया विच्छिन्नचेतनः अच्छिन्नचेतनः कूटवन्निर्विकारेण स्थितः कूटस्थ उच्यते कूटवन्निर्विकारेण स्थितः कूटस्थ उच्यते। कूटस्थमुच्यते। अत्र आचार्यः विद्यारण्यमुनिः कूटस्थलक्षणं प्रतिपाद्यते। अधिष्ठान यः यः देहद्वयावच्छिन्नचेतनः, देहद्वयं स्थूलशरीरं सूक्ष्मशरीरं च देहद्वयम् अवच्छिन्नं चैतन्यं, देहद्वयावच्छिन्नः चेतनः अधिष्ठानतया, एतदपि तम्बुते एव, अधिष्ठानतया कूटवत् निर्विकारेण यः स्थितः भवति सः कूटस्थः इति उच्यते। कूटस्थः कः? यः कूटवत् निर्विकारेण स्थितः कः सः? देहद्वयावच्छिन्नः चिन्नचेतनः अधिष्ठानतया सः कूटस्थः। पूर्वतन श्लोके चैतन्य चतुष्टयम् आचार्येण उक्तं कूटस्थ ब्रह्म जीव ईश्वर इति। कूटस्थः कः इति पृच्छेत् अत्र कूटस्थस्य कूटस्थचैतन्यस्य लक्षणम् अथवा परिभाषा कूटस्थ कः इति आचार्यः वदति। तत्र देहाद्वयचिन्नत्वम् उपाधि, तदेव उपाधिः। अत्र बिन्दुद्वयमस्ति, देहद्वय अवच्छिन्नत्वं कूटस्थनिर्विकारत्वम्। देहद्वयं शरीरे देहद्वयं वर्तते, सूक्ष्मशरीरम् अस्ति, स्थूलशरीरं दृश्यते, पञ्चीकृत भूतैः निर्मितं दृश्यमानम् इदं शरीरं स्थूलशरीरं, तथा सूक्ष्मशरीरमपि। स्थूलशरीरम् अस्ति चेत् सूक्ष्मशरीरमपि अस्ति। जीवानां ये जीवाः न इदानीं सन्ति न तु मृताः, न तु मृतशरीरेषु, मृतशरीरे सूक्ष्मशरीरं नास्ति। मृतशरीरे सूक्ष्मशरीरं नास्ति, तत् सः एव मरणम् इति। यदा सूक्ष्मशरीरं स्थूलशरीरात् पृथक् भवति, सः एव मरणम् इति कथ्यते। सूक्ष्मशरीरस्य पृथक्करणम् एव मरणम्। यः जीवितः अस्ति इदानीं तस्य शरीरद्वयम् अस्ति इति वक्तुं शक्यते। देहद्वयं वर्तते जीवानां, स्थूलशरीरं सूक्ष्मशरीरं। स्थूलशरीरं किं? तत्त्वबोधे दृष्टं। स्थूलशरीरं भोगायतनम् इत्यादि। कथं निर्मीयते स्थूलशरीरं? पञ्चीकृत भूतैः, पंचीकृत ग्रासिफिकेशन ऑफ एलिमेंट्स, पंचीकृत भूतैः निर्मितं भवति स्थूल शरीरं। पंचीकृत सूक्ष्म शरीरं कथं भवति? सूक्ष्म शरीरं तु अपञ्चीकृत। अस्माभिः तत्त्वबोधे सूक्ष्म स्थूल शरीरं किम् इति तत्र अस्माभिः दृष्टं। तत्र किम् उक्तं? पञ्चीकृत महाभूतैः कृतं। तदेव प्रथम शब्दः।
पंचीकृत महाभूतैः कृतं सत्कृतं सत् कर्मजन्यं कर्म अस्ति अतः एव सूक्ष्म स्थूलशरीरं भवति कर्मजन्यं सुखादि सुखदुःखादि भोगायतनं शरीरं तस्य विकाराः सन्ति षड्विकाराः अस्ति जायते वर्धते विपरिणमते अपक्ष्यते विनश्यति इति षड् विकारवत् स्थूलशरीरम् इति दृष्टम् सूक्ष्मशरीरं किम् सूक्ष्मशरीरम् इत्युक्ते अन्तःकरण प्राण इन्द्रियादिभिः युक्तं लिङ्गशरीरं सूक्ष्मशरीरम् इति सूक्ष्मशरीरस्य अन्यनाम लिङ्गशरीरम् सूक्ष्मशरीरं किम् अपञ्चीकृत पञ्चमहाभूतैः कृतं सत् कर्मजन्यं सुखदुःखादिभोगसाधनं पञ्चज्ञानेन्द्रियाणि पञ्चकर्मेन्द्रियाणि पञ्चप्राणादयः मनश्चैकं बुद्धिश्चैका एवं सप्तदश कलाभिः सह यत् तिष्ठति तत् सूक्ष्मशरीरं consists of 17 अथवा 19 लिङ्गशरीरम् यद्यपि चैतन्यं सर्वव्यापी वर्तते तथापि एतस्य देहद्वयस्य अथवा देहद्वयेन परिच्छिन्नः इव भवति देहाभ्याम् अवच्छिन्नं यथा घटेन घटाकाशः इव यद्यपि आकाशः तु आकाशः तस्य महाकाशस्य यथा घटेन महाकाशः परिच्छिन्नवत् दृश्यते घटेन अतः एव घटाकाशः इति उच्यते तद्वत् एतेन देहद्वयेन चैतन्यं ब्रह्मचैतन्यम् अवच्छिन्नम् इव प्रतीयते यत् चैतन्यम् अवच्छिन्नम् इव प्रतीयते तत् कूटस्थचैतन्यं व्यष्टि साक्षि चैतन्यम् इति देहद्वय अवच्छिन्नचेताः इति पदेन उक्तमस्ति कूटवत् निर्विकारत्वम् कूटः इत्युक्ते किम् कूटः इत्युक्ते एन्विल् अयोघनः मेड ऑफ आयरन कुत्र अस्ति कः प्रयुज्य कः तस्य प्रयोगं करोति लोहाकारः ब्लैक स्मिथ तत्र किं करोति सः लोहखण्डस्य तस्मिन्नेव उपरि निधाय ताडयति तत्र रूपपरिवर्तनं करोति लोहानां परिवर्तनं रूपपरिवर्तनं करोति तथापि कूटस्य परिवर्तनं भवति वा न भवति कूटः यथा आसीत् तथा एव भवति अपरिवर्तनीयः भवति दृढः भवति कूटः यथा कूटः विना परिवर्तनं विना तिष्ठति अन्यानां लोहानां परिवर्तने सः साहाय्यं करोति न तु साक्षात् किन्तु तस्मिन् एव लोहखण्डानां निधाय लोहाकारः ताडयति लोहखण्डानां परिवर्तनं करोति तथापि कूटः सर्वथा परिवर्तनीयः भवति कूटः भवति अतः तद्वत् यद्यपि शरीराणां विकारः परिवर्तनं सदा भवति शरीरं तु सदा निरन्तरं परिवर्तते एव शरीरं तु अस्ति जायते वर्धते
वर्धते वर्धते वर्धते अपरिणमते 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 अपक्षीयते क्षीयते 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 अन्ते विनश्यति परिवर्तन विना शरीरं न तिष्ठति तत्र जाग्रत् स्वप्न सुषुप्ति इति अवस्थाः अपि परिवर्तन्ते तथापि यत् चैतन्यम् अस्ति यत् चैतन्यं देहद्वयावच्छिन्नः छिन्नः चेतनः अस्ति यत् चैतन्यम् अस्ति तत्तु कूटवत् अचलं भवति निर्विकारं भवति कूटवत् अपरिवर्तनीयं भवति अतः एव कूटस्थः इत्युक्ते कूटस्थपदेन साक्षी चैतन्यम् अभिहितं भवति कूटस्थ चैतन्यं कूटवत् निर्विकारेण निर्विकारेण न तु विकारः अधिष्ठानतया इत्यपि अधिष्ठानता कूटस्थं चैतन्यम् अधिष्ठानतया यथा तिष्ठति कूटस्थः यथा अधिष्ठानतया तिष्ठति लोहाखण्डानां तद्वत् शरीरद्वयस्य अधिष्ठानरूपेण भवति चैतन्यम् कूटस्थचैतन्यस्य सत्तां स्फूर्ति इत्युक्ते अस्तित्वम् अस्ति भाति सः अस्ति चैतन्यम् अस्ति चैतन्यं भाति सत्तां स्फूर्तिं च एव प्राप्य बुद्धिः विचारशक्तिं प्राप्नोति बुद्धिः विचारयति कथं विचारयति कथं बुद्धेः विचारशक्तिः कुतः आगच्छति बुद्धौ बुद्धेः कूटस्थचैतन्यात् एव मनः संकल्पयति कथं कूटस्थचैतन्यस्य सत्तां स्फूर्तिं प्राप्य एव मनः संकल्पयति बुद्धिः विचारयति प्राणाः अपि पंचप्राणाः सन्ति शरीरेषु तदपि स्वस्वकार्याणि कुर्वन्ति तेन एव स्थूल शरीरं चेष्टते अतः यत् चैतन्यम् अधिष्ठानतया भवति तस्मिन् शरीरे यत् चैतन्यम् अधिष्ठानतया भवति तस्मिन् एव शरीरद्वयस्य अध्यस्थं भवति अध्यस्थशरीरस्य अध्यस्थानां शरीराणां शरीरद्वयमस्ति किल अध्यस्थानां शरीराणां चेतनवत्वं कूटस्थचैतन्यात् एव भवति इति कृत्य अतः आचार्येण उक्तम् अधिष्ठानतया इति रज्जुः अस्ति रज्जुः अधिष्ठानं भवति रज्जौ सर्पः अध्यस्थं भवति यथा रज्जुः सर्प ब्रह्मस्य अधिष्ठानं भवति तथा एव कूटस्थः चैतन्यं शरीर ब्रह्मस्य शरीर अभिमानस्य ब्रह्मस्य अधिष्ठानं भवति यदा सर्पः दृश्यते सर्पः अध्यस्थं तेन अधिष्ठानम् अवश्यं भवति इति वक्तुं शक्यते ज्ञातुं शक्यते अध्यस्थस्य भावः अधिष्ठानं विना नास्ति अध्यस्थम् अस्ति अतः अधिष्ठानं भवति एव तद्वत् शरीरद्वयम् अस्ति अतः अध्यस्थशरीरद्वयस्य अधिष्ठानरूपेण कूटस्थचैतन्यं भवति अतः एव उक्तम् अधिष्ठानतया कूटस्थचैतन्यं वर्तते तच्चैतन्यं यद्यपि वर्तते देहद्वयेन अवच्छिन्नः भवति देहद्वयावच्छिन्नः देहद्वयं देहयोः द्वयं देहद्वयं किं तत् द्वयं स्थूलं च सूक्ष्मं च शरीरद्वयं देहद्वयेन अवच्छिन्नः देहद्वयावच्छिन्नः
देहद्वयावच्छिन्नः च असौ चेतनः देहद्वयावच्छिन्नः देहद्वयावच्छिन्न चेतनः चेतनः इति यद्यपि चेतनः चेतनं पुल्लिङ्गशब्दः चेतनः इति बहुव्रीहि समासः देहद्वयावच्छिन्नः चेतनः यः सः कूटस्थः देहद्वयावचेतनः कूटस्थः न तु कर्मधारया बहुव्रीहि अधिष्ठानतया तिष्ठते आधाररूपेण कूटवत् निर्विकारेण विकारशून्येन निर्विकारः इत्युक्ते निर्गतः विकारः यस्मात् निर्विकारम् अथवा अविद्यमानः विकारः इति वक्तुं शक्यते अविद्यमानः विकारः यस्मिन् तत् निर्विकारः स्थितः कूटस्थः इति इदानीं टीका एवं दृष्टान्तभूतम् आकाश चतुष्टयं व्युत्पाद्य तत्र पूर्व श्लोके 18तम श्लोके दृष्टान्तभूतं दृष्टान्तेन आकाश चतुष्टयं व्युत्पादयति आचार्यः जलाकाश मेघाकाशः इत्यादि दाष्टान्तिके तत्र प्रथमतया उद्दिष्टं यत् कूटस्थं तद् व्युत्पादयति आचार्यः अधिष्ठान इति पंचीकृत अपंचीभूत कार्यत्वेन स्थूल सूक्ष्म रूपस्य देहद्वयस्य स्थूल शरीरं पंचीकृतं सूक्ष्म शरीरम् अपंचीकृतम् अथवा स्थूल पंचीकृत अपंचीभूत कार्यत्वेन देहद्वयस्य अविद्याकल्पितस्य आधारतया अविद्याकल्पितस्य आधारतया अधिष्ठानतया वर्तमानत्वेन ताभ्यां देहद्वयाभ्यां यः आत्मा अवच्छिन्नः आत्मा कूटस्थ इति उच्यते तत्र कूटस्थ शब्द प्रवृत्तौ निमित्तम् आह कूटवत् कूटस्थ इति किमर्थम् उच्यते तस्य निमित्तम् आह कूटवत् निर्विकारेण कूटवत् कूटः इत्युक्ते एन्विल् यथा लोहाकारः लोहानां परिवर्तनाय कूटः प्रयुज्यते तथापि कूटः निर्विकारः अचलः तिष्ठति तस्मिन्नेव लोहानां परिवर्तनम् आनयति लोहाकारः तद्वत् इति निमित्तम् आह शब्द कूटस्थ शब्दस्य प्रवृत्तिः तस्य प्रवृत्तौ निमित्तम् आह कूटवत् इति अधिष्ठानरूपेण तिष्ठति इति कूटस्थ चैतन्यं कूटस्थः इति उच्यते भवतु अग्रे किमुक्तं तत्र प्रतिबिम्बितं चित् प्रतिबिम्बक प्राणानां जीवः संसारेण स युज्यते जीवः कथं संसारी भवति तदुक्तम् अग्रिमश्लोके पश्यामः कूटस्थे कल्पिता बुद्धिः तत्र चित् प्रतिबिम्बकः जीवः इति अग्रिमश्लोके उक्तं तत्तु अग्रिमकक्षायां पश्यामः ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ धन्यवादः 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 जी one doubt Yes. Kootakanaka it joins and it joins two things No it doesn't join two things angle means anvil have you not seen anvil okay in the ironsmith shop you will see so he will heat the iron pieces red hot yeah
suppose the huli lila பண்றதுக்கு நான் யூஸ் பண்ணும் suppose மாதிரி ஒரு iron piece they will Chisel heat it will be. red hot iron and they have to beat that iron. How they will beat? Where they will keep? On the floor? Floor will break. So they will keep on a heavy metal piece. Oh, that is called kuta. That is called kota anvil. You can Google it and find it. We have used, in fact, anvil in our engineering lab, mechanical lab. Anvil. We'll heat the iron pieces, keep it on the anvil, and then strike it. Bring it to the shape what we require. Okay. The iron piece alone will undergo change. What about kutaha? The base, strong base. That is heavy and it will not even shake. What is the word for that in English? ANVIL. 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 Okay. Angle naturally. Not angle. Okay. Anvil. So I couldn't. Okay. Anvil. Yes. Now I've seen the picture, the photo. Okay. Thank you. Dhanyawad.